आय नमः दामोदराय नमः संकर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः कुरुप्रजाभ्यो भजन्नः पशुभ्यः तिर्भवतु श्रीमन्महागणाधिपतये नमः लक्ष्मीनारायणाभ्याम् उत्तरायणे ग्रीष्मऋतौ महामांगल्यप्रथमासोत्तमे पुण्यपवित्रे शुभे विघ्नता परिसमाप्त्यर्थं महागणपतिस्मरणं च करिष्मुतते नमः जाते रुद्रशिवातनूरघोरा पापकासिनी संतमया गिरिसंता विजाकसी जामि भुंगिरिसंत हस्ते विभर्गतवे शिवांगिरिद्रतांकुरुमाहित्वा तमम्मा विधियन्धनुः कपर्दिनो विशल्यो बाणवान्नुदाहार्याः सादृष्टो मृडत्वाङ्गन्धर्वा आखानस्त्वामिन्द्रस्त्वां बृहस्पति अम्मा जद्देवे कुत्र्यायुगन्तन्नो अस्तु मा नमो बिल्मिने च कवचिने च नमो बर्मिणे च बरूथिने च नमः श्रुताय च श्रुतसेनाय देवता वरुणो देव कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि धीरस्तु उत्तरोत्तरवृद्धिरस्तु श्रीविश्वेश्वरः प्रसन्नोऽस्तु सत्या सन्तु यजमानस्य कामाः नमः पार्वतीपतये हर हर महादेव नमः शम्भवे जलशम्भवे नमो नमः शम्भवे शम्भवे जलशम्भवे शम्भवे च मयो भवे च शम्भवे च मयो भवे शम्भव इति शम्भवे च मयो भवे च मयो भवे आय नमः दामोदराय नमः संकर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः कुरुप्रजाभ्यो भजन्नः पशुभ्यः तिर्भवतु श्रीमन्महागणाधिपतये नमः लक्ष्मीनारायणाभ्याम् उत्तरायणे ग्रीष्मऋतौ महामांगल्यप्रथमासोत्तमे पुण्यपवित्रे शुभे विघ्नता परिसमाप्त्यर्थं महागणपतिस्मरणं च करिष्मुतते नमः जाते रुद्रशिवातनूरघोरा पापकासिनी संतमया गिरिसंता विजाकसी जामि भुंगिरिसंत हस्ते विभर्गतवे शिवांगिरिद्रतांकुरुमाहित्वा तमम्मा विधियन्धनुः कपर्दिनो विशल्यो बाणवान्नुदाहार्याः सादृष्टो मृडत्वाङ्गन्धर्वा आखानस्त्वामिन्द्रस्त्वां बृहस्पति अम्मा जद्देवे कुत्र्यायुगन्तन्नो अस्तु मा नमो बिल्मिने च कवचिने च नमो बर्मिणे च बरूथिने च नमः श्रुताय च श्रुतसेनाय देवता वरुणो देव कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि धीरस्तु उत्तरोत्तरवृद्धिरस्तु श्रीविश्वेश्वरः प्रसन्नोऽस्तु सत्या सन्तु यजमानस्य कामाः नमः पार्वतीपतये हर हर महादेव नमः शम्भवे जलशम्भवे नमो नमः